Mooka Panchasati, Mandasmita Shatakam. Mandasmita Shatakam is 100 verses on Ambal Kamakshi's glorious smile. Here, Mooka Kavi dedicates 100 verses to the captivating, radiant and gentle smile of Ambal Kamakshi. And that brings utmost joy and solace to all her devotees. Mandasmita Shatakam, Slokas 1-10. Badnimo vayamanjalim pratidinam bandachidedhinam kandarpagama tantra moola gurave kalyanakili bhuve kamakshya ganasara punjarajase कामाद्रुहश्चक्षुषाम् मन्दारस्तबकः प्रभामदमुषे मन्दस्मितज्योतिषे सद्रीचे नवमल्लिका सुमनसाम् नासाग्रमुक्तामणेः आचार्याय मृणालकाण्डमहसाम् नैसर्गिकाय द्विषे स्वर्धुन्यासः युध्वने हिमरुचे अर्धासनाद्यासिने कामाक्ष्यास्मितमञ्जरी धवलिमा द्वैताय तस्मै नमः कर्पूरद्युतिचातुरीमतितराम् अल्पीयसीम् कुर्वती दौर्भाग्योदयमेव संविदधति दौशाकरीणाम् द्विषाम् शुल्लानेव मनोज्ञमल्लिनिकरान् फुल्लानपि व्यञ्जति कामाक्ष्याम् मृदुलस्मिताम् शुलहरी कामप्रसूरस्तु मे यापि नस्तनमण्डलोपरिलसत् कर्पूरलेपायते या नीलेक्षणरात्रिकान्तिततिषु ज्योत्स्ना प्ररोहायते या सौन्दर्यदुनीतरङ्गततिषु व्यालोलहंसायते कामाक्ष्या शिशिरीकरोतु हृदयम् सा मे स्मितप्राचुरी येषाम् गच्छति पूर्वपक्षसरणिम् कौमुद्वतश्वेतिमा येषाम् सन्ततमारुरुक्षति तुला कक्ष्याम् शरच्चन्द्रमाः येषामिच्छति कम्बुरप्यसुलभाम् अन्तेव सत्प्रक्रियाम् कामाक्ष्या ममताम् हरन्तु मम ते हासद्विषामङ्कुराः आशासामसु सन्ततम् विदधति नैषाकरीम् व्याक्रियाम् काशानामभिमानभङ्गकलना कौशल्यमाबिभ्रति ईशानेन विलोकिता सकुतुकम् कामाक्षि ते कल्मष क्लेशापायकरी च कास्ति लहरी मन्दस्मितज्योतिषा आरूढस्य समुन्नतस्तनतटी साम्राज्यसिंहासनम् कन्दर्पस्य विभोर्जगत्त्रयजय प्राकट्यमुद्रानिधे यस्याश्चामरचातुरीम् कलयते रश्मिच्छटा चञ्चला सा मन्दस्मितमञ्जरी भवतु नः कामाय कामाक्षि ते शम्भोर्या परिरम्भ सम्भ्रमविधौ
नैर्मल्यसीमानिधिः गैर्वाणीव तरङ्गिनी कृतमृदु स्यन्दाम् कलिन्दात्मजाम् कल्माषीकुरुते कलङ्कसुषमाम् कण्ठस्थलीचुम्बिनीम् कामाक्ष्या स्मितकन्दली भवतु नः कल्याणसन्दोहिनी जेतुम् हारलतामिव स्तनतटीम् सञ्जग्मुषी सन्ततम् गन्तुम् निर्मलतामिव द्विगुणिताम् मग्ना कृपास्रोतसी लब्धुम् विस्मयनीयतामिव हरम् रागाकुलम् कुर्वती मञ्जुस्ते स्मितमञ्जरी भवभयम् मत्नातु कामाक्षि मे श्वेतापि प्रकटम् निशाकररुचाम् मालिन्यमातन्वती शीतापि स्मरपावकम् पशुपतेः सन्दुक्षयन्ती सदा स्वाभाव्याददराश्रितापि नमताम् उच्चैर्दिशन्ती गतिम् कामाक्षी स्फुटमन्तरा स्फुरतु न त्वन्मन्दहासप्रभा श्रीमात्रे नमः।